गोप्यवूचुः। जयति तेऽधिकं जन्मना व्रजश्रयत इन्दिरा साधु तत्र हि। दयितदृश्यतां त्वां दिदृक्षतां त्वयि गता सवस्त्वां विचिन्वते। व्रजजनार्तिहन् वीरयोषितान् निजजनस्मयध्वंसनस्मित। भज सखे भवे किङ्करी स्मनो जलरुहाननं चारुदर्शयन्। शरदुदाशये साधुजातसत्सरसिजोदरः श्रीमुषादृशा। सुरतनाथ ते शुल्कदासिका वरद निघ्नतो नेह किं वधः। विषजलाशयाद्व्यालराक्षसाद्वर्षमारुताद्वैद्युतानलात्। वृषमयाद्भयाद्विश्वतो मुखाद्वृषभते वयं रक्षिता मुहुः। स खलु गोपिकानन्दनो भवानखिलदेहिनामन्तरात्मदृक्। विखनसार्चितो विश्वगुप्तये सख उदेयिवान् सात्वताङ्कुले। विरचिता भयं वृष्णिवर्यते शरणमीयुषां संसृतेर्भयात्। करसरोरुहं कान्तकामदं शिरसि देहिनः श्रीकरग्रहम्। प्रणतदेहिनां पापकर्शनं तृणचरानुगं श्रीनिकेतनम्। फणिफणार्पितं ते पदाम्बुजं कृणुकुचेषु नः कृन्धिः हृच्छयम्। मधुरया गिरावल्गुवाक्यया बुधमनोज्ञया पुष्करेक्षणा। विधिकरीरिमा वीरमुह्यतीरधरसीधुनाप्याययस्वनः। तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहम्। श्रवणमङ्गलं श्रीमदाततं भुवि गृह्णन्ति ते भूरिदा जनाः। प्रहसितं प्रियप्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलम्। रहसि संविदो या हृदि स्पृशः कुहकनो मनः क्षोभयन्ति हि। चलसि यद्व्रजाच्चारयन् पशून् नलिनसुन्दरं नाथ ते पदम्। शिलतृणाङ्कुरैः सीदतीति नः कलिलतां मनः कान्तगच्छति। दिनपरीक्षये नीलकुन्तलैर्वनरुहाननं बिभ्रदावृतम्। वनरजस्वलं दर्शयन् मुहुर्मनसि न स्मरं वीरयच्छसि। प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि। चरणपङ्कजं शन्तमं च ते रमणनस्तनेष्वर्पयाधिहन्। सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम्। इतररागविस्मारणं नृणां वितरवीरनस्ते धरामृतम्। अटति यद्भवानह्निकाननं त्रुटियुगायते त्वामपश्यताम्। कुटिलकुन्तलं श्रीमुखं च ते जडवदीक्षतां पक्ष्मनुदृशाम्। पतिसुतान्वयभ्रातृबान्धवानतिविलङ्घ्यते ह्यच्युतागताः। गतिविदस्तवोद्गीतमोहिताः कितवयोषितः कस्त्यजेन्निशि। रहसि संविदं हृच्छयोदयं प्रहसिताननं प्रेमवीक्षणम्। बृहदुरश्रियो वीरवीक्ष्यते मुहुरतिस्पृहा मुह्यते मनः। व्रजवनौकसां व्यक्तिरङ्गते वृजिनहन्त्र्यलं विश्वमङ्गलम्। भजमनाक्चनस्त्वत्स्पृहात्मनां स्वजनहृद्रुजां यन्निषूदनम्। श्रीशुक उवाच इति गोप्यः प्रगायन्त्यः प्रलपन्त्यश्च चित्रधा। रुरुदुः सुस्वरं राजन् कृष्णदर्शनलालसाः। तासामाविरभूच्छौरिस्मयमानमुखाम्बुजः। पीताम्बरधरस्त्रग्वी साक्षान्मन्मथमन्मथः। तं विलोक्यागतं प्रेष्ठं प्रीत्युत्फुल्लदृशो बलाः। उत्तस्थुर्युगपत्सर्वास्तन्वः प्राणमिवागतम्। काचित्कराम्बुजं शौरेर्जगृहेऽञ्जलिना मुदा। काचिद्दधार तद्बाहुमंसे चन्दनरूषितम्। काचिदञ्जलिना गृह्णात्तन्वी ताम्बूलचर्वितम्। एका तदङ्घ्रियुगलं सन्तप्तस्तनयोरधात्। एका भ्रुकुटिमाबध्य प्रेमसंरम्भविह्वला। प्रत्यवैक्षत्कटाक्षेण निर्दष्टदशनच्छदा। अपरा निमिषं दृग्भ्याञ्जुषाणा तन्मुखाम्बुजम्।
आपीतमपि नातृप्यत् सन्तस्तच्चरणं यथा तङ्काचिन्नेत्ररन्ध्रेण हृदि कृत्य निमील्य च पुलकाङ्ग्युपगुह्यास्ते योगीवानन्दनिर्भरा सर्वास्ताः केशवालोकपरमोत्सवनिर्वृताः जहुर्विरहजन्तापं प्राज्ञं प्राप्य यथा जनः ताभिर्विधूतशोकाभिर्भगवानच्युतो नृप व्यरोचताधिकं तातपुरुषः शक्तिभिर्यथा ताः समादाय कालिन्द्या निर्विश्य पुलिनं विभुः विकसत्कुन्दमन्दारसुरभ्यनिलषट्पदम् शरच्चन्द्रांशुसन्दोहध्वस्तदोषातमः शिवम् कृष्णेहायास्ततरलाचितकोमलवालुकम् तद्दर्शनाह्लादविधूतः हृद्रुजो मनोरथान्तं श्रुतयो यथा ययुः स्वैरुत्तरीयैः कुचकुङ्कुमाङ्कितैरचीकृपन्नासनमात्मबन्धवे तत्रोपविष्टो भगवान् स ईश्वरो योगेश्वरान्तर्हृदि कल्पितासनः चकास गोपी परिषद्गतोर्चितस्त्रैलोक्यलक्ष्मीकपदं वपुर्दधत् सभाजयित्वा तमनङ्गदीपनं सहासलीले क्षणविभ्रमद्भ्रुवः संस्पर्शनोत्काङ्ककृताङ्गहृच्छयं संस्तभ्य ईषत्कुपिता बभाषिरे गोप्यवूचुः भजतोऽनुभजन्त्येक एक एतद्विपर्ययम् नोभयांश्च भजन्त्यन्य एतन्नो ब्रूहि साधु भोः श्रीभगवानुवाच मिथो भजन्ति ये सख्यस्वार्थैकान्तोद्यमाहिते न तत्र सौहृदं धर्मस्वार्थं तद्वित्तनान्यथा भजन्त्यभजतो ये वै करुणाः पितरो यथा धर्मो निरपवादोऽत्र सौहृदं च सुमध्यमाः भजतोऽपि न वै केचिद्भजन्त्यभजतः कुतः आत्मारामाह्याप्तकामाह्यकृतज्ञा गुरुद्रुहः नाहन्तु सख्यो भजतोऽपि जन्तून् भजाम्यमीषामनुवृत्तयो यथा तथैव मत्तः फलसम्पदस्युरुच्चावचाः कल्पतरोरिवार्थिनाम् यथा धनो लब्धधने विनष्टे तच्चिन्तयान्यन्निभृतन्न वेद एवं मदर्थार्पितलोकवेदस्वानां हि वो मय्यनुवृत्तयो बलाः मया परोक्षं भजतातिरोहितं सासूयितुं नार्हथ मां प्रियं प्रियाः न पारयेऽहन्निरवद्य संयुजां सुसाधुकृत्यं विबुधायुषापि वः यो मां भजेद्दुर्जरदेहशृङ्खलाः संवृश्च वृद्धिं प्रतियाति सोऽधुना श्रीशुक उवाच इत्थं भगवतो गोप्यः श्रुत्वा वाचः सुपेशलाः जहुर्विरहजन्तापं तत्सङ्गोपचिताशिषः तत्रारभत गोविन्दो रासक्रीडामनुव्रतैः स्त्रीरत्नैरन्वितः प्रीतैरन्योन्याबद्धबाहुभिः रासोत्सवः सम्प्रवृत्तो गोपीमण्डलमण्डितः योगेश्वरेण कृष्णेन तासां मध्ये द्वयोर्द्वयोः प्रविष्टेन गृहीतानां कण्ठे स्वनिकटं स्त्रियः यन्मन्येरतनभस्तावद्विमानशतसङ्कुलम् दिवौकसां सदाराणामौत्सुक्यनिभृतात्मनाम् ततो दुन्दुभयो नेदुःखात्पेतुः पुष्पवृष्टयः जगुर्गन्धर्वपतयः सस्त्रीकास्तद्यशोमलम् वलयानान्नूपुराणां किङ्किणीनां च योषिताम् सप्रियाणामभूच्छब्दस्तु मुलो रासमण्डले तत्रापि शुशुभे ताभिर्भगवान् देवकीसुतः मध्ये मणीनां हैमानां महामरकतो यथा पादन्यासैर्भुजविधुतिभिः सुस्मितैर्भ्रूविलासैः भज्यन्मध्यैश्चलकुचपटैः कुण्डलैर्गण्डलोलैः स्विद्यन्मुख्यः कबररशनाग्रन्थयः कृष्णवध्वो गायन्त्यस्तन्तडित इव ता मेघचक्रे विरेजुः उच्चैर्जगुः कृतमदा रक्तकण्ठ्यो रतिप्रियाः
कृष्णाभिमर्शमुदिता यद्गीतेनेदमावृतम् काचित् समं मुकुन्देन स्वरजातिरमिश्रिताः उन्निन्ये पूजिता तेन प्रीयता साधु साध्विति तदेव ध्रुवमुन्निन्ये तस्यै मानं च बह्वदात् काचिद्रासपरिश्रान्ता पार्श्वस्थस्य गदाभृतः जग्राह बाहुना स्कन्धं स्रवत्कबरमल्लिका तत्रैकां सगतं बाहुं कृष्णस्योत्पलसौरभम् चन्दनालिप्तमाघ्राय हृष्टरोमा चुचुम्बः कस्याश्चिन्नाट्यविक्षिप्तकुण्डलत्विषभूषितम् गण्डं गण्डे सन्दधत्या आदात्ताम्बूलचर्वितम् नृत्यती गायती काचित् कूजन्नूपुरमेखला पार्श्वस्थाच्युतहस्ताब्जं श्रान्ताधात्स्तनयोः शिवम् गोप्यो लब्ध्वाच्युतं कान्तं श्रिय एकान्तवल्लभम् गृहीतकण्ठ्यस्तद्दोर्भ्यां गायन्त्यस्तं विजह्रिरे कर्णोत्पलालकविटङ्ककपोलघर्मवक्त्रश्रियो वलयनूपुरघोषवाद्यैः गोप्यः समं भगवता न नृतुस्मकेशस्रस्तस्रजो भ्रमरगायकरासगोष्ठ्याम् एवं परिष्वङ्गकराभिमर्शस्निग्धे क्षणोद्दामविलासहासैः रेमे रमेशो व्रजकामिनीभिर्यथा स्वतन्त्रः प्रतिघं विडम्बयन् तदङ्गसङ्गप्रमदाकुलेन्द्रियाः केशान्दुकूलं कुचपट्टिकां वा त्यक्तुं पतिं वोढुमलं व्रजस्त्रियो विस्रस्तमाल्याभरणाः कुरूद्वः कृष्णविक्रीडितं वीक्ष्य व्यमुह्यन्तसुरस्त्रियः कामार्दिताः शशाङ्कश्च सगणो विस्मितोऽभवत् कृत्वा तावन्तमात्मानं यावतीर्गोपयोषितः रराम भगवांस्ताभिरात्मा रामोऽपि लीलया तासां रतिविहारेण श्रान्तानां वदनानि सह प्रामृजत्करुणः प्रेम्णा शन्तमेनाङ्गपाणिना गोप्यस्फुरन्मकरकुण्डलकुन्तलत्विड्गण्डश्रिया सुरतः सनिरीक्षणेन मानन्दधत्यऋषभस्य जगुः कृतानि पुण्यानि तत्कररुहस्पर्शप्रमोदाः ताभिर्ययौ शममपोहितुमङ्गसङ्गध्वस्तस्रजः सुकुचकुङ्कुमरञ्जितायाः गन्धर्वपालिभिरनुद्रुत आविशद्वाश्रान्तो गजीभिर्भराडिव भिन्नसेतुः सोऽन्तर्जले युवतिभिः परिषिच्यमानः प्रेमेक्षितप्रहसिताभिरभिष्टुताङ्गः वैमानिकैः कुसुमवर्षिभिरीड्यमानो रेमे स्वयं सरतिरत्र गजेन्द्रलीलः ततश्च कृष्णोपवने जलस्थलप्रसूनगन्धानिलजुष्टदिक्तटे चचारभृङ्गप्रमदागणावृतो यथा मदच्युद्विरदः करेणुभिः एवं शशाङ्कांशु विराजिता निशास्स सत्यकामो नुरताबलागणः शिशेव आत्मन्यवरुद्धसौभगः सर्वाः शरत्काव्यकथारसाश्रयाः राजोवाच संस्थापनाय धर्मस्य प्रशमायेतरस्य च अवतीर्णो हि भगवानंशेन जगदीश्वरः स कथं धर्मसेतूनां वक्ता कर्ताभिरक्षिता प्रतीपमाचरद्ब्रह्मन् परदाराभिमर्शनम् आत्मा रामो यदुपतिः कृतवान् वै जुगुप्सितम् किमभिप्राय एतन्नः संशयं छिन्धि सुव्रत श्रीशुक उवाच धर्मव्यतिक्रमो दृष्ट ईश्वराणां च साहसम् तेजीयसान्न दोषाय वह्नेः सर्वभुजो यथा नैतत्समाचरेज्जातु मनसापि ह्यनीश्वरः नश्यत्याश्वाचरन्मौढ्याद्यथा रुद्रोऽपि बद्विषम् ईश्वराणां वचः सत्यं तथैवाचरितं क्वचित् तेषां यत्स्ववचो युक्तं बुद्धिमान्नैतदाचरेत् कुशलाचरितेनैषामिह चार्थो न विद्यते विपर्ययेण चानर्थो निरहङ्कारिणां प्रभो
किमुताखिलसत्त्वानान्तिर्यङ्मर्त्यदिवौकसाम् ईशितुश्चेशितव्यानां कुशलाकुशलान्वयः यत्पादपङ्कजपरागनिषेव तृप्ता योगप्रभावविधुताखिलकर्मबन्धाः स्वैरञ्चरन्ति मुनयोऽपि न नह्यमानास्तस्येच्छयात्तव पुषः कुत एव बन्धः गोपीनां तत्पतीनां च सर्वेषामपि देहिनाम् योऽन्तश्चरति सोऽध्यक्ष एष क्रीडनदेहभाक् अनुग्रहाय भक्तानां मानुषं देहमाश्रितः भजते तादृशीं क्रीडां यां श्रुत्वा तत्परो भवेत् नासूयन् नृपकृष्णाय मोहितास्तस्य मायया मन्यमाना स्वपार्श्वस्थान् स्वान् स्वान् दारान् व्रजौकसः ब्रह्मरात्रौ उपावृत्ते वासुदेवानुमोदिताः अनिच्छन्त्यो ययुर्गोप्य स्वगृहान् भगवत्प्रियाः विक्रीडितं व्रजवधूभिरिदं च विष्णोः श्रद्धान्वितोऽनुशृणुयादथ वर्णयेद्यः भक्तिं परां भगवति प्रतिलभ्य कामं हृद्रोगमाश्वपहिनोत्यचिरेण धीरः श्रीशुक उवाच एकदा देवयात्रायां गोपाला जातकौतुकाः अनोभिरनडुद्युक्तैः प्रययुस्तेऽम्बिकावनम् तत्र स्नात्वा सरस्वत्यां देवं पशुपतिं प्रभुम् आनर्चुरर्हणैर्भक्त्या देवीं च नृपतेऽम्बिकाम् गावो हिरण्यं वासांसि मधुमध्वन्नमादृताः ब्राह्मणेभ्यो ददुः सर्वे देवो नः प्रीयतामिति ऊषुः सरस्वतीतीरे जलं प्राश्ययतव्रताः रजनीन्तां महाभागनन्दसन्नन्दकादयः कश्चिन्महानहिस्तस्मिन् विपिनेति बुभुक्षितः यदृच्छया गतो नन्दं शयानमुरगोग्रसीत् स चुक्रोशाहिनाग्रस्तः कृष्णकृष्णमहानयम् सर्पो मां ग्रसते तात प्रपन्नं परिमोचय तस्य चाक्रन्दितं श्रुत्वा गोपालाः सहसोत्थिताः ग्रस्तं च दृष्ट्वा सम्भ्रान्ताः सर्पं विव्यधुरुल्मुखैः अलातैर्हन्यमानोऽपि नामुञ्चत्तमुरङ्गमः तमस्पृशत्पदाभ्येत्य भगवान् सात्वतां पतिः स वै भगवतः श्रीमत्पादस्पर्शहताशुभः भेजे सर्पवपुर्हित्वा रूपं विद्याधरार्चितम् तमपृच्छदृषीकेशः प्रणतं समुपस्थितम् दीप्यमानेन वपुषा पुरुषं हेममालिनम् को भवान् परया लक्ष्म्या रोचतेऽद्भुतदर्शनः कथं जुगुप्सितामेतां गतिं वा प्रापितो वशः सर्प उवाच अहं विद्याधरः कश्चित् सुदर्शन इति श्रुतः श्रिया स्वरूपसम्पत्त्या विमानेनाचरन् दिशः ऋषीन् विरूपानङ्गिरसः प्राहसं रूपदर्पितः तैरिमां प्रापितो योनिं प्रलब्धस्वेन पाप्मना शापो मेऽनुग्रहायैव कृतस्तैः करुणात्मभिः यदहं लोकगुरुणा पादस्पृष्टो हताशुभः तन्त्वाहं भवभीतानां प्रपन्नानां भयापहम् आपृच्छे शापनिर्मुक्तः पादस्पर्शादमीवहन् प्रपन्नोऽस्मि महायोगिन्महापुरुषसत्पते अनुजानीहि मां कृष्ण सर्वलोकेश्वरेश्वर ब्रह्मदण्डाद्विमुक्तोऽहं सद्यस्तेऽच्युतदर्शनात् यन्नाम गृह्णन्नखिलान् श्रोतॄनात्मानमेव च सद्यः पुनाति किं भूयस्तस्य स्पृष्टः पदाहिते श्रीशुक उवाच इत्यनुज्ञाप्यदाशार्हं परिक्रम्याभिवाद्य च सुदर्शनो दिवं यातः कृच्छ्रान्नन्दश्च मोचितः निशाम्य कृष्णस्य तदात्मवैभवं व्रजौकसो विस्मितचेतसस्ततः
समाप्य तस्मिन्नियमं पुनर्व्रजन् नृपाययुस्तत्कथयन्त आदृताः। कदाचिदथ गोविन्दो रामश्चाद्भुतविक्रमः विजह्रतुर्वने रात्र्यां मध्यगौ व्रजयोषिताम्। उपगीयमानौ ललितं स्त्रीजनैर्बद्धसौहृदैः स्वलङ्कृतानुलिप्ताङ्गौ स्त्रग्विणौ विरजाम्बरौ। निशामुखं मानयन्ता उदितोडुपतारकम् मल्लिकागन्धमत्तालिजुष्टं कुमुदवायुना। जगतुः सर्वभूतानां मनःश्रवणमङ्गलम् तौ कल्पयन्तौ युगपत्स्वरमण्डलमूर्च्छनाम्। गोप्यस्तद्गीतमाकर्ण्य मूर्च्छिता नाविदन् नृप क्लथद्दुकूलमात्मानं स्रस्तकेशस्रजन् ततः। एवं विक्रीडतोः स्वैरङ्गायतोः सम्प्रमत्तवत् शङ्खचूड इति ख्यातो धनदानुचरोऽभ्यगात्। तयोर्निरीक्षतोरेव तन्नाथं प्रमदाजनम् क्रोशन्तं कालयामास दिश्युदीच्यामशङ्कितः। क्रोशन्तं कृष्णरामेति विलोक्य स्वपरिग्रहम् यथागादस्युनाग्रस्ता भ्रातरावन्वधावताम्। मा भैष्टेत्यभयारावौ तालहस्तौ मनस्विनौ आसेदतुस्तन्तरसा त्वरितं गुह्यकाधमम्। सवीक्ष्य तावनुप्राप्तौ कालमृत्यु इवोद्विजन् विसृज्य स्त्रीजनं मूढः प्राद्रवज्जीवनेच्छया। तमन्वधावद्गोविन्दो यत्र यत्र स धावति जिहीर्षुस्तच्छिरो रत्नन्तस्थौ रक्षन् स्त्रियो बलः। अविदूर इवाभ्येत्य शिरस्तस्य दुरात्मनः जहारमुष्टिनैवाङ्गसः चूडामणिं विभुः। शङ्खचूडन्निहत्यैवं मणिमादाय भासुरम् अग्रजाया ददात्प्रीत्या पश्यन्तीनां च योषिताम्। श्रीशुक उवाच गोप्यः कृष्णे वनं याते तमनुद्रुतचेतसः कृष्णलीलां प्रगायन्त्यो निन्युर्दुःखेन वासरान्। गोप्यवूचुः वामबाहुकृतवामकपोलो वल्गितभ्रुरधरार्पितवेणुम् कोमलाङ्गुलिभिराश्रितमार्गं गोप्य ईरयति यत्र मुकुन्दः। व्योमयानवनिताः सह सिद्धैर्विस्मितास्तदुपधार्य सलज्जाः काममार्गणसमर्पितचित्ताः कश्मलं ययुरपस्मृतनीव्यः। हन्तचित्रमबलाः शृणुतेदं हारभास उरसि स्थितविद्युत् नन्दसूनुरयमार्तजनानां शर्मदो यर्हि कूजितवेणुः। वृन्दशो व्रजवृषो मृगगावो वेणुवाद्यहृतचेतसयेत्य दन्तदष्टकवला धृतकर्णा निद्रिता लिखितचित्रमिवासन्। बर्हिणस्तबकधातुपलाशैर्बद्धमल्लपरिबर्हविडम्बः कर्हिचित्सबल आलिसगोपैर्गाः समाह्वयति यत्र मुकुन्दः। तर्हि भुग्नगतयः सरितो वै तत्पदाम्बुजरजो निलनीतम् आमृशन् पयसि वा बहुपुण्याः प्रेमवेपितभुजा हतवेगाः। अनुचरैः समनुवर्णितवीर्य आदिपूरुष इवाचलभूतिः वनचरो गिरितटेषु चरन्तीर्वेणुनाह्वयति गाः स यदा हि। वनलतास्तरव आत्मनि विष्णुं व्यञ्जयन्त इव पुष्पफलाढ्याः प्रणतभारविटपा मधुधाराः प्रेमश्रुष्टतनवः ससृजुः स्म। दर्शनीयविकचोत्पलमाला दिव्यगन्धतुलसी मधुमत्तैः अलिकुलैरलघुगीतमभीष्टमाद्रियद्यर्हि सन्धितवेणुः। सरसिसारसहंसविहङ्गाश्चारुगीतहृतचेतसयेत्य हरिमुपासतते यतचित्ताहन्तमीलितदृशोद्धृतमौनाः। सह बलस्रगवतं सविलासः सानुषुक्षितिभृतो व्रजदेव्यः आह्वयद्यर्हि वेणुरवेण जातहर्ष उपरम्भति विश्वम्।
महदतिक्रमणशङ्कितचेता मन्दमन्दमनुगर्जति मेघः सुहृदमभ्यवर्षत्सु मनोभिश्छायया च विदधे वितपत्रम् विविधगोपचरणेषु विदग्धो वेणुवाद्यमधुरान् निजशिक्षाम् तव सुतः सति यदाधरबिम्बे दत्तवेणुरनयत्स्वरजातीः सुमनसस्तदुपधार्य सुरेशाः शक्रशर्वपरमेष्ठिपुरोगाः कवय आनतकन्धरगात्राः विस्मयं ययुरनिश्चिततत्त्वाः निजपदाब्जदलैर्ध्वजवज्रनीरजाङ्कुशविचित्रललामैः व्रजभुवः प्रशमयन् खुरतोदं वर्ष्मधुर्यगतिरीरितवेणुः व्रजमितेन वयं सविलासवीक्षणार्पितमनो भववेगाः व्रजगतिं गमिता न विदामः कश्मलेन कबरं वसनं वा मणिधरः क्वचिदागमयन् गामालया दयितगन्धतुलस्या प्रणयिनोऽनुचरस्य कदांसे प्रक्षिपन् भुजमगायत यत्र क्वणितवेणुमुपवञ्चितचित्ताः कृष्णमीयुरनुकृष्णगृहिण्यः गुणगणार्णमनुगम्य हरिण्यो गोपिका इव विमुक्तगृहेशाः कुन्ददामकृतकौतुकवेषो गोपगोधनवृतो यमुनायाम् नन्दसूनुरनघे तव वत्सो नर्मदः प्रणयिनां विजहार मन्दवायुरुपवात्यनुकूलं मानयन् मलयजस्पर्शेन बन्दिनस्तमुपदेवगणा ये वाद्यगीतबलिभिः परिवव्रुः वत्सलो व्रजगवां यदगाधो वन्द्यमानचरणः पथिवृद्धैः कृत्स्नगोधनमपोह्य दिनान्ते गीतवेणुरनुगोद्धृतकीर्तिः उत्सवं श्रममपोह्य दृशीनामुद्वहन् खुररजश्छुरितस्रक् दित्सयैति सुहृदाशिष एष देवकी जठरभूरुडुराजः मदविघूर्णितलोचन ईशन्मानदस्वसुहृदां वनमाली बदरपाण्डुवदनो मृदुगण्डं मण्डयन् कनककुण्डललक्ष्म्या यदुपतिर्द्विरदराजविहारो यामिनीपतिरिवैष दिनान्ते मुदितवक्त्र उपयाति दुरन्तं मोचयन् व्रजगवान् दिनतापम् श्रीशुक उवाच एवं व्रजस्त्रियो राजन् कृष्णलीलानुगायतीः रेमिरेहस्सु तच्चित्तास्तन्मनस्का महोदयाः श्रीशुक उवाच अथ तर्ह्यागतो गोष्ठमरिष्टो वृषभासुरः महीं महाककुत्कायः कम्पयन् खुरविक्षताम् रवमाणः खरतरं पदा च विलिखन्महीम् उद्यम्य पुच्छमभ्राणिविषाणाग्रेण चोद्धरन् किञ्चिच्छकृन्मुञ्चन् मूत्रयन् स्तब्धलोचनः यस्य निर्ह्रादितेनाङ्गनिष्ठुरेण गवान् नृणाम् पतन्त्यकालतो गर्भाः स्रवन्ति स्म भयेन वै निर्विशन्ति घना यस्य ककुद्यचलशङ्कया तन्तीक्ष्णशृङ्गमुद्वीक्ष्य गोप्यो गोपाश्च तत्रसुः पशवो दुद्रुवुर्भीता राजन् सन्त्यज्य गोकुलम् कृष्णकृष्णेति ते सर्वे गोविन्दं शरणं ययुः भगवानथ तद्वीक्ष्य गोकुलं भयविद्रुतम् मा भैष्टेति गिराश्वास्य वृषासुरमुपाह्वयत् गोपालैः पशुभिर्मन्दत्रासितैः किमसत्तमा बलदर्पहाहन् दुष्टानां त्वद्विधानां दुरात्मनाम् इत्यास्फोट्याच्युतोरिष्टन् तलशब्देन कोपयन् सख्युरंसे भुजाभोगं प्रसार्यावस्थितो हरिः सोऽप्येवं कोपितोरिष्टः खुरेणावनिमुल्लिखन् उद्यत्पुच्छभ्रमन्मेघः क्रुद्धः कृष्णमुपाद्रवत् अग्रन्यस्तविषाणाग्रस्तब्धासृग्लोचनोच्युतम् कट्याक्षिप्याद्रवत्तूर्णमिन्द्रमुक्तोशनिर्यथा गृहीत्वा शृङ्गयोस्तं वा अष्टादशपदानि सह प्रत्यपोवाह भगवान् गजः प्रतिगजं यथा सोपविद्धो भगवता पुनरुत्थाय सत्वरः
आपतत्स्विन्न सर्वाङ्गो निःश्वसन् क्रोधमूर्च्छितः तमापतन्तं स निगृह्य शृङ्गयोः पदासमाक्रम्य निपात्य भूतले निष्पीडयामास यथार्द्रमम्बरं कृत्वा विषाणेन जघानसोपतत् असृग्वमन्मूत्रशकृत्समुत्सृजन् क्षिपंश्च पादाननिमीलिते क्षणः जगामकृच्छ्रन्निरते रथक्षयं पुष्पैः किरन्तो हरिमीडिरे सुराः एवं ककुद्मिनं हत्वा स्तूयमानः स्वजातिभिः विवेश भगवान् गोष्ठं गोपीनान्नयनोत्सवः अरिष्टे निहते गोष्ठे कृष्णेनाद्भुतकर्मणा कंसाय प्राह भगवान् नारदो देवदर्शनः यशोदायाः सुतां कन्यान् देवक्याः कृष्णमेव च रामं च रोहिणीपुत्रं वसुदेवेन बिभ्यता न्यस्तौ स्वमित्रे नन्दे वैयाभ्यान्ते पुरुषा हताः निशम्य तद्भोजपतिः कोपात् प्रचलितेन्द्रियः निशातमसिमा दत्तवसुदेवजिघांसया निवारितो नारदेन तत्सुतौ मृत्युमात्मनः ज्ञात्वा लोहमयैः पाशैर्बबन्धसः भार्यया प्रतियाते तु देवर्षौ कंस आशास्य केशिनम् प्रेषयामास हन्येतां भवता रामकेशवौ ततो मुष्टिकचाणूरछलकोसलकादिकान् अमात्यान् हस्तिपांश्चैव समाहूयाह भोजराट् भो भो निशम्यतामेतद्वीरचाणूरमुष्टिकौ नन्दव्रजे किलासाते सुतावानकदुन्दुभेः रामकृष्णौ सुतौ मह्यं मृत्युकालनिदर्शितौ भवद्भ्यामिह सम्प्राप्तौ हन्येतां मल्ललीलया मञ्चाः क्रियन्तां विविधा मल्लरङ्गपरिश्रिताः पौराजानपदाः सर्वे पश्यन्तु स्वैरसंयुगम् महामात्रनिबोधेदं वचो मम महामते गजः कुवलया पीडः प्रभिन्नकरटामुखः संस्थाप्योद्वारिरङ्गस्य करारोपितमुद्गरः तेन ते तत्र हन्तव्यौ सुतावानकदुन्दुभेः सोऽप्याकुलमतिः प्राह निहन्तव्यौ कथं मया स्वश्रीयौ भोजराजस्य कंसस्य जगतीपतेः इत्युक्तस्तेन कंसस्तु महामात्रेण दुर्मतिः उवाच भूयो वचनं समेतान् श्रावयन् नृप कंस उवाच शृणुध्वमेतद्वचनं मयोदितं निशम्य सर्वे हृदि धारयन्तु तत् येनाहमेतेष्वसुहृत्वमादितश्चरामि बन्धुष्वपि तस्य कारणम् माता मम महाभागा कदाचित् कमलेक्षणा विचचारगृहोद्याने मन्दमारुतवीजिते प्रोत्फुल्लाशोकबकुलपूगपुन्नागशोभिते भ्रमद्भ्रमरसङ्घाते कूजत्कोकिलसङ्कुले नृत्यच्छिखण्डिनिवहे मर्कटाटोपसुन्दरे वसन्तसमये रम्ये सालमण्डलमण्डिते चरन्ती तत्र मे माता चिन्तयामास सुव्रता भर्तारं कामसन्तप्ता ऋतुस्नाता स्वलङ्कृता तत्रैव कश्चिद्गन्धर्वो द्रुमिलो नाम नामतः चरन्नन्तर्हितः काले दृष्ट्वा तामेकचारिणीम् विज्ञाय चिन्तितं तस्याः सर्वसत्त्वाशयार्थवित् उग्रसेनवपुर्बिभ्रत्सस्मितालापवीक्षितम् तामाससादकामार्तः कामयानां पतिव्रताम् अजानमाना साभ्येत्यरेमे तेन समं वने सा तं विदित्वा रमणेतरं सती नितान्तखेदा विललोचनाशया उवाच कस्त्वङ्कितवार्यगर्हितं दुरात्मना येन कृतं त्वयेदृशम् इति ब्रुवन्तीं परिसान्त्वयन् शनैः स दीर्घबाहुर्द्रुमिलोऽभ्यभाषत वयं हि गन्धर्वकुलोद्भवाः प्रिये गीर्वाणतुल्या मरवल्लभानुगाः
भवादृशीनां मनुजाङ्गनानां जानीहि भद्रे सुलभावयन्न च जराविनाशाद्यखिलाधिभागिनां नृणां सुराणां महदन्तरं प्रिये इति ब्रुवन्तं सा भूयः प्राह क्रोधाकुलेन्द्रिया किं मां सान्त्वयसे भूयः कृत्वेत्थं दुष्टचेष्टितम् इमानतिक्रम्य जलाग्निमेदिनी समीरणाकाशनिशेषसूर्यान् दिक्कालधर्मानवधार्य येन दुरात्मनेत्थं मलिनीकृताहम् गजेनेव मदान्धेन पद्मिनी वनमध्यगा विशृङ्खलेन विमला येनाहं मलिनीकृता सत्वं किमिति मां भूयः सान्त्वयस्यमराधमा इति ब्रुवन्तीं प्रोवाच स भूयः शापशङ्कितः अनुलोमः सरोजाक्षि मनुष्यासु दिवौकसाम् नराणां देवकान्तासु प्रतिलोमो हि सङ्गमः जानीहि नाहमागस्कृत्तेन पङ्कजगन्धिनी तस्मात्ते जायते पुत्रो मद्वीर्यन्न वृथा भवेत् श्रीमान् धीमान् महोत्साहो न मे वाग्जायते मृषा इत्येवं वादिनं क्रुद्धा माता मम यशस्विनी प्राह सन्त्यज्य सन्तप्ता पातिव्रत्यं सुदुर्लभम् निस्सेतोर्भिन्नवृत्तस्य पापस्योन्मार्गवर्तिनः क्रूरस्ते तनयो भूयात् साहसी निर्दयो घृणः नानुग्राह्यो देवतानां द्विजानां च तपस्विनाम् इत्थं वदन्त्यां तस्यां सक्रुद्धायां शापशङ्कितः तावकानां भवेच्छत्रुरित्युक्त्वान्तरधीयत गते तस्मिन्महोद्यानान् माता मम तपस्विनी केनाप्यज्ञातवृत्तान्ता गृहानेवाभ्यपद्यत ततः सा गर्भमालम्ब्य कालेनैव सुषावमाम् इति मे नारदः प्राह कदाचिद् भगवान् ऋषिः ततः प्रभृत्य हन्द्वेष्मितानेतान् बन्धुदुर्जनान् यूयं तत्र प्रमाणं हि द्विषन्त्येतेऽपि मां सदा उग्रसेनं च दुर्बुद्धिमाहुकं च दुराशयम् वसुदेवं च कितवमन्याश्च तदुपाश्रयान् हत्वा न जायते दोषो मम गन्धर्वजन्मनः तेनादेक्ष्यामि पुरुषं हन्येतामिति तावहम् ताभ्यां हताभ्यां बालाभ्यां कुञ्जरेण बलीयसा कृत्वा पारत्रिकीं पूजां यान्तु तत्पदवीमिमे वसुदेवोग्रसेनौ च तथान्यौ नन्ददेवकौ गोपाला यादवाश्चैव ये चान्ये ताननुव्रताः पश्यन्तु निभृतैर्नेत्रैर्हन्यमानौ स्वदारकौ आहूयन्तां जनपदाः पश्यन्तु मम पौरुषम् महामात्रत्वया भद्ररङ्गद्वार्यपनीयताम् द्विपः कुवलया पीडो जहितेन ममाहितौ आरभ्यतां धनुर्यागश्चतुर्दश्यां यथाविधि विशसन्तु पशून्मेध्यान् भूतराजाय मीढुषे इत्याज्ञाप्यार्थतत्त्वज्ञमाहूय यदुपुङ्गवम् गृहीत्वा पाणिना पाणिं तत्राक्रूरमुवाचः भो भो दानपते मह्यं क्रियतां मैत्रमादृतः नान्यस्त्वत्तो हिततमो विद्यते भोजवृष्णिषु अतस्त्वामाश्रितः सौम्यकार्यगौरवसाधनम् यथेन्द्रो विष्णुमाश्रित्य स्वार्थमध्यगमद्विभुः गच्छनन्दव्रजन् तत्र सुतावानकदुन्दुभेः आसाते ताविहानेन रथेनानयमाचिरम् निसृष्टः किल मे मृत्युर्देवैर्वैकुण्ठसंश्रयैः तावानयसमङ्गोपैर्नन्दाद्यैः साभ्युपायनैः घातयिष्य इहानीतौ कालकल्पेन हस्तिना यदि मुक्तौ ततो मल्लैर्घातये वैद्युतोपमैः तयोर्निहतयोस्तप्तान् वसुदेवपुरोगमान्
तद्बन्धून् निहनिष्यामि वृष्णिभोजदशार्हकान् उग्रसेनं मत्पितरं स्थविरं राज्यकामुकम् तद्भ्रातरं देवकं च ये चान्ये विद्विषो मम ततश्चैषा महीमित्रभवित्री नष्टकण्टका जरासन्धो मम गुरुर्विविधोदयितः सखा शम्बरो नरको बाणो मय्येव कृतसौहृदाः तैरहं सुरपक्षीयान् हत्वा भोक्ष्ये महीन् नृपान् एतज्ज्ञात्वानय क्षिप्रं रामकृष्णाविहार्भकौ धनुर्यागनिरीक्षार्थं द्रष्टुं यदुपुरश्रियम् अक्रूर उवाच राजन्मनीषितं सम्यक् तव चावद्यमार्जनम् सिद्ध्यसिद्ध्योः समं कुर्याद्दैवं हि फलभावनम् मनोरथान् करोत्युच्चैर्जनो दैवहतानपि युज्यते हर्षशोकाभ्यां तथाप्याज्ञां करोमि ते श्रीशुक उवाच एवमादिश्य चाक्रूरं मन्त्रिणश्च विसृज्य सः प्रविवेशगृहं कंसस्तथा क्रूरस्वमालयम् श्रीशुक उवाच केशी तु कंसप्रहितः खुरैर्महीं महाहयो निर्दरयन् मनोजवः सटावधूताभ्रविमानसङ्कुलं कुर्वन्नभोह्रेषितभीषिताखिलः विशालनेत्रो विकटास्य कोटरो बृहद्गलो नीलमहाम्बुदोपमः दुराशयः कंसहितं चिकीर्षुर्व्रजं सनन्दस्य जगामकम्पयन् तन्त्रासयन्तं भगवान् स्वगोकुलं स्वह्रेषितैर्बालविघूर्णिताम्बुदम् आत्मानमाजौ मृगयन्तमग्रणीरुपाह्वयन् सव्यनदन् मृगेन्द्रवत् सतन्निशम्याभिमुखो मुखेन खं पिबन्निवाभ्यद्रवदत्यमर्षणः जघानपद्भ्यामरविन्दलोचनं दुरासदश्चण्डजवो दुरत्ययः तद्वञ्चयित्वा तमधोक्षजोरुषा प्रगृह्य दोर्भ्यां परिविध्यपादयोः सावज्ञमुत्सृज्य धनुष्शतान्तरे यथोरगन्तार्क्ष्यसुतो व्यवस्थितः सलब्धसंज्ञः पुनरुत्थितो मुखं व्यादाय केशी तरसा पतद्हरिम् सोऽप्यस्य वक्त्रे भुजमुत्तरं स्मयन् प्रवेशयामास यथोरगम्बिले दन्तानिपेतुर्भगवद्भुजस्पृशस्ते केशिनस्तप्तमयस्पृशो यथा बाहुश्च तद्देहगतो महात्मनो यथा मयः संववृधे उपेक्षितः समेधमानेन स कृष्णबाहुना निरुद्धवायुश्चरणाश्च विक्षिपन् प्रस्विन्नगात्रः परिवृत्तलोचनः पपातलम्बं विसृजन् क्षितौ व्यसुः तद्देहतः कर्कटिकाफलोपमाद्व्यसोरपाकृष्य भुजं महाभुजः अविस्मितो यन्निहतारिरुस्त्रियैः प्रसूनवर्षैर्ववृषद्भिरीडितः देवर्षिरुपसङ्गम्य भगवत्प्रवरो नृप कृष्णमक्लिष्टकर्माणं रहसीदमभाषत कृष्णकृष्णाप्रमेयात्मन् योगेश जगदीश्वर वासुदेवाखिलावाससात्वतां प्रवरप्रभो त्वमात्मा सर्वभूतानामेको ज्योतिरिवैधसाम् गूढो गुहाशयः साक्षी महापुरुष ईश्वरः आत्मनात्माश्रयः पूर्वं मायया सृजसे गुणान् तैरिदं सत्यसङ्कल्पसृजस्यस्य वसीश्वरः सत्वं भूभारभूतानां दैत्यप्रमथरक्षसाम् अवतीर्णो विनाशाय साधूनां रक्षणाय च दिष्ट्या ते निहतो दैत्यो लीलयायं हया कृतिः अस्य ह्रेषितसन्त्रस्तास्त्यजन्त्यनिमिषादिवम् चाणूरं मुष्टिकं चैव मल्लानन्यांश्च हस्तिपान् कंसं च निहतं द्रक्ष्ये परश्वो हनिते विभो तस्यानुशङ्खयवनमुराणान्नरकस्य च पारिजातस्य हरणमिन्द्रस्य च पराजयम् उद्वाहं वीरकन्यानां वीर्यशुल्कादिलक्षणम् नगस्य मोक्षणं पापाद्वारकायां जगत्पते।
स्यमन्तकस्य च मणेरादानं सह भार्यया मृतपुत्रप्रदानं च ब्राह्मणस्य स्वधामतः पौण्ड्रकस्य वधं पश्चात् काशीपुर्याश्च दीपनम् दन्तवक्रस्य निधनं चैद्यस्य च महाक्रतौ यानि चान्यानि वीर्याणि द्वारकामावसन् भवान् कर्ता द्रक्ष्याम्यहन्तानि गेयानि कविभिर्भुवि अथ ते कालरूपस्य क्षपयिष्णोरमुष्य वै अक्षोहिणीनान्निधनं द्रक्ष्याम्यर्जुनसारथेः विशुद्धविज्ञानघनं स्वसंस्थया समाप्तसर्वार्थममोघवर्तिनं स्वतेजसा नित्यनिवृत्तमाया गुणप्रवाहं भगवन्तमीमहि त्वामीश्वरं स्वाश्रयमात्ममायया विनिर्मिताशेषविशेषकल्पनम् क्रीडार्थमाद्यन्तमनुष्यविग्रहं नतोऽस्मि धुर्यं यदुवृष्णिसात्वताम् श्रीशुक उवाच एवं यदुपतिं कृष्णं भगवतः प्रवरो मुनिः प्रणिपत्याभ्यनुज्ञातो ययौ तद्दर्शनोत्सवः भगवानपि गोविन्दो हत्वा केशिनमाहवे पशूनपालयत्पालैः प्रीतैर्व्रजसुखावहः एकदा ते पशून् पालाश्चारयन्तोद्रिसानुषु चक्रुर्निलायनक्रीडाञ्चोरपालापदेशतः तत्रासन् कतिचिच्चोराः पालाश्च कतिचिन्नृप मेषायिताश्च तत्रैके विजह्रुरकुतो भयाः मयपुत्रो महामायो व्यामो गोपालरूपधृक् मेषायितानपोवाह प्रायश्चोरायितो बहून् गिरिदर्यां विनिक्षिप्य नीतं महासुरः शिलयापि दधे द्वारं चतुःपञ्चावशेषिताः तस्य तत्कर्म विज्ञाय कृष्णः शरणदः सताम् गोपान्नयन्तं जग्राहवृकं हरिरिवौजसा स निजं रूपमास्थाय गिरीन्द्रसदृशं बली इच्छन् विमोक्तुमात्मानं नाशक्नोद्ग्रहणातुरः तन्निगृह्याच्युतो दोर्भ्यां पातयित्वा महीतले पश्यतान् दिवि देवानां पशुमारममारयत् गुहापिधानं निर्भिद्य गोपान् निस्सार्य कृच्छ्रतः स्तूयमानः सुरैर्गोपैः प्रविवेश स्वगोकुलम् श्रीशुक उवाच अक्रूरोऽपि च तां रात्रिं मधुपुर्यां महामतिः उषित्वा रथमास्थाय प्रययौ नन्दगोकुलम् गच्छन् पथि महाभागो भगवत्यम्बुजे क्षणे भक्तिं परामुपगत एवमेतदचिन्तयत् अक्रूर उवाच किं मया चरितं भद्रं किं तप्तं परमं तपः किं वाथाप्यर्हते दत्तं यद्रक्ष्याम्यद्य केशवम् ममैतद्दुर्लभं मन्ये उत्तमश्लोकदर्शनम् विषयात्मनो यथा ब्रह्मकीर्तनं शूद्रजन्मनः मैवं मामवमंस्यामि स्यादेवाच्युतदर्शनम् ह्रियमाणः कालनद्या क्वचित्तरति कश्चन ममाद्या मङ्गलं नष्टं फलवांश्चैव मे भवः यन्नमस्ये भगवतो योगिध्येयाङ्घ्रिपङ्कजम् कंसोपताद्याकृतमेत्यनुग्रहं द्रक्ष्ये घ्रिपद्मं प्रहितो मुना हरेः कृतावतारस्य दुरत्ययन्तमः पूर्वेतरन्यन्नखमण्डलत्विषा यदर्चितं ब्रह्मभवादिभिः सुरैः श्रिया च देव्या मुनिभिः स सात्वतैः गोचारणायानुचरैश्चरद्वने यद्गोपिकानां कुचकुङ्कुमाङ्कितम् द्रक्ष्यामि नूनं सुकपोलनासिकं स्मितावलोकारुणकञ्जलोचनम् मुखं मुकुन्दस्य गुडालकावृतं प्रदक्षिणं मे प्रचरन्ति वै मृगाः अप्यद्य विष्णोर्मनुजत्वमीयुषो भारावताराय भुवो निजेच्छया लावण्यधाम्नो भवितोपलम्भनं मह्यन्ननु स्यात् फलमद्य सन्दृशः
यैक्षिताहं रहितोऽप्यसत्सतो स्वतेजसा पास्ततमोभिदाभ्रमः स्वमाययात्मन् रचितेषु तत्सन् प्राणादिभिर्जन्तुषु भाति चित्रधा यस्याखिलामीवहभिः सुमङ्गलैर्वाचो विमिश्रा गुणकर्मजन्मभिः प्राणन्ति शुम्भन्ति पुनन्ति वै जगद्यास्तद्विरक्ताः स्युरशोभनामताः स चावतीर्णः किल सात्वतान्वये स्वसेतुपाला मरवर्यशर्मकृत् यशोवितन्वन् व्रज आस्त ईश्वरो गायन्ति देवास्तदशेषमङ्गलम् तन्त्वद्यनूनं महताङ्गतिं गुरुन् त्रैलोक्यकान्तं दृशिमन्महोत्सवम् रूपं दधानं श्रिय ईप्सितास्पदं द्रक्ष्ये ममासन्नुषसः सुदर्शनाः अप्यङ्घ्रिमूले पतितस्य मे विभुः शिरस्य धास्यन्निजहस्तपङ्कजम् दत्ताभयं कालभुजङ्गरं हसा प्रोद्वेजितानां शरणैषिणां नृणाम् समर्हणं यत्र निधाय कौशिकस्तथा बलिश्चापजगत्त्रयेन्द्रताम् यद्वा विहारे व्रजयोषितां श्रमं स्पर्शेन सौगन्धिकगन्ध्यपानुदत् न मय्युपैत्यप्रियबुद्धिमच्युतः कंसस्य भृत्यः प्रहितोऽपि विश्वदृक् योऽन्तर्बहिश्चेतस एतदीहितं क्षेत्रज्ञ ईक्षत्यमलेन चक्षुषा अप्यङ्घ्रिमूले पतितं कृताञ्जलिं मामीक्षते सस्मितमार्द्रया दृशा सपद्यपध्वस्तसमस्तकिल्बिषो वोढामुदं वीतविशङ्क ऊर्जिताम् सुहृत्तमज्ञातिमनन्यदैवतं दोर्भ्यां बृहद्भ्यां परिरप्स्यतेऽथ माम् आत्मा हि तीर्थी क्रियते तदैव मे बन्धश्च कामात्मक उच्छ्वसित्यतः लब्धाङ्गसङ्गं प्रणतं कृताञ्जलिं मां वक्ष्यते क्रूरततेत्युरुश्रवाः तदा वयं जन्मभृतो महीयसा नैवादृतो योऽधिगमुष्य जन्म तत् न तस्य कश्चिद्दयितः सुहृत्तमो न वा प्रियो द्वेष्य उपेक्ष्य एव च तथापि भक्तान् भजते यथा यथा सुरद्रुमो यद्वदुपाश्रितार्थदः किञ्चाग्रजो मावनतं यदुत्तमस्मयन् परिष्वज्य गृहीतसञ्चितौ गृहं प्रवेश्याप्तसमस्तसत्कृतं सम्प्रक्ष्यते कंसकृतं सबन्धुषु श्रीशुक उवाच इति सञ्चिन्तयन् कृष्णं श्वफल्कतनयोध्वनि रथेन गोकुलं प्राप्तः सूर्यश्चास्तगिरिन् नृप पदानि तस्याखिललोकपालकिरीटचूडामणिपादरेणोः ददर्शगोष्ठे क्षितिकौतुकानि विलिक्षितान्यब्जयवाङ्कुशाद्यैः तद्दर्शनाह्लादविवृद्धसम्भ्रमः प्रेम्णोत्थरोमाश्रुकलाकुले क्षणः रथादवस्कन्द्य सतेष्वचेष्टतप्रभोरिमान्यङ्घ्रिरजांस्यहो इति ददर्श कृष्णं रामं च व्रजे गोदोहनं गतौ पीतनीलाम्बरधरौ शारदाम्बुरुहे क्षणौ किशोरौ श्यामलश्वेतौ श्रीनिकेतौ बृहद्भुजौ सुसुखौ सुन्दरवरौ बालद्विरदविक्रमौ ध्वजवज्राङ्कुशाम्भोजैश्चिह्नितैरङ्घ्रिभिर्व्रजम् शोभमानौ महात्मानौ सानुक्रोशस्मिते क्षणौ उदाररुचिरक्रीडौ स्रग्विणौ वनमालिनौ पुण्यगन्धानुलिप्ताङ्गौ स्नातौ विरजवाससौ प्रधानपुरुषावाद्यौ जगद्धेतु जगत्पति अवतीर्णौ जगत्यर्थे स्वांशेन बलकेशवौ दिशो वितिमिराराजन् कुर्वाणौ प्रभया स्वया यथा मारकतः शैलो रौप्यश्च कनकाचितौ रथात्तूर्णमवप्लुत्य सोऽक्रूरस्नेहविह्वलः पपातचरणोपान्ते दण्डवद्रामकृष्णयोः भगवद्दर्शनाह्लादबाष्पपर्याकुले क्षणः पुलकाङ्कित औत्कण्ठ्यात् स्वाख्यानेनाशकन् नृप भगवांस्तदभिप्रेत्य रथाङ्गाङ्कितपाणिना परिरेभेभ्युपाकृष्य प्रीतः प्रणतवत्सलः सङ्कर्षणश्च प्रणतमुपगुह्य महामनाः
गृहीत्वा पाणिना पाणिमनयत्सानुजो गृहम् पृष्ट्वाथ स्वागतं तस्मै निवेद्य परमासनम् प्रक्षाल्य विधिवत्पादौ मधुपर्कारहमाहरत् निवेद्यगाञ्चातिथये संवाह्य श्रान्तमादृतः अन्नं बहुगुणं मेध्यं श्रद्धयोपाहरद्विभुः तस्मै भुक्तवते प्रीत्या रामः परमधर्मवित् मुखवासैर्गन्धमाल्यैः परां प्रीतिं व्यधात् पुनः। श्रीशुक उवाच सुखोपविष्टः पर्यङ्के रामकृष्णानुमोदितः लेभे मनोरथान् सर्वान् पथियान् सचकारः किमलभ्यं भगवति प्रसन्ने श्रीनिकेतने तथापि तत्परा राजन्नैव वाञ्छन्ति किञ्चन सायन्तनाशनं कृत्वा भगवान् देवकीसुतः सुहृत्सुवृत्तिं कंसस्य पप्रच्छान्यच्चिकीर्षितम् पृष्टो भगवता सर्वं वर्णयामास माधवः वैरानुबन्धं यदुषु वसुदेववधोद्यमम् यत्सन्देशो यदर्थे वा दूतः सम्प्रेषितः स्वयं यदुक्तन्नारदेनास्य स्वजन्मानकदुन्दुभेः श्रुत्वा क्रूरवचः कृष्णो बलश्च परवीरः प्रहस्यनन्दं पितरं राज्ञादिष्टं विजज्ञतुः गोपान् समादिशत्सोऽपि गृह्यतां सर्वगोरसः उपायनानि गृह्णीध्वं युज्यन्तां शकटानि च यास्यामश्वो मधुपुरीं दास्यामो नृपते रसान् द्रक्ष्यामः सुमहत्पर्व यान्ति जानपदाः किल एवमाघोषयत्क्षत्रानन्दगोपस्वगोकुले गोप्यस्तास्तदुपश्रुत्य बभूवुर्व्यथिताशयाः रामकृष्णौ पुरीं नेतुमक्रूरं व्रजमागतम् काश्चित्तत्कृतः हृत्ता पश्वासम्लानमुखश्रियः स्रंसद्दुकूलवलयकेशग्रन्थ्यश्च काश्चन अन्याश्च तदनुध्याननिवृत्ताशेषवृत्तयः नाभ्यजानन्निमं लोकमात्मलोकं गता इव स्मरन्त्यश्चापराः शौरेरनुरागस्मितेरिताः हृदि स्पृशश्चित्रपदा गिरः सम्मुमुहुस्त्रियः गतिं सुललिताञ्चेष्टां स्निग्धः सावलोकनम् शोकापहानि नर्माणि प्रोद्दामचरितानि च चिन्तयन्त्यो मुकुन्दस्य भीता विरहकातराः समेताः सङ्घषः प्रोचुरश्रुमुख्योच्युताशयाः गोप्यवूचुः अहो विधातस्तव न क्वचिद्दया संयोज्य मैत्र्या प्रणयेन देहिनः तांश्चाकृतार्थान् वियुनङ्क्षपार्थकं विचेष्टितं तेऽर्भकचेष्टितं यथा यस्त्वं प्रदर्श्यासितकुन्तलावृतं मुकुन्दवक्त्रं सुकपोलमुन्नसम् शोकापनोदस्मितलेशसुन्दरं करोषि पारोक्ष्यमसाधुते कृतम् क्रूरस्त्वमक्रूरसमाख्यया स्मृतश्चक्षुर्हि दत्तं हरसे बताज्ञवत् येनैकदेशेऽखिलसर्गसौष्ठवं तदीयमद्राक्ष्मवयं मधुद्विषः ननन्दसूनुः क्षणभङ्गसौहृदः समीक्षते न स्वकृतातुरा अपि विहाय गेहान् स्वजनान् सुतान् पतीन् स्वदास्य मद्धोपगता नवप्रियः सुखं प्रभाता रजनीयमाशिषः सत्या बभूवुः पुरयोषितान् ध्रुवम् याः सम्प्रविष्टस्य मुखं व्रजस्पतेः पास्यन्त्यपाङ्गोत्कलितस्मितासवम् तासां मुकुन्दो मधुमञ्जुभाषितैर्गृहीतचित्तः परवान्मनस्व्यपि कथं पुनर्नः प्रतियास्यते बलाग्राम्या अलज्जास्मितविभ्रमद्भ्रुवः अद्य ध्रुवं तत्र दृशां महोत्सवोदाशार्हभोजान्धकवृष्णिसात्वताम् महोत्सवं श्रीरमणं गुणास्पदं द्रक्ष्यन्ति ये चाध्वनिदेवकीसुतम् मयि तद्विधस्याकरुणस्य नाम भूदक्रूर इत्येतदतीव दारुणः
योऽसावनाश्वास्य सुदुःखितं जनं प्रियात् प्रियन्नेष्यति पारमध्वनः अनार्द्रधीरेश समास्थितो रथं तमन्वमी च त्वरयन्ति दुर्मदाः गोपा अनोभिस्थविरैरुपेक्षितं दैवं च नोद्य प्रतिकूलमीहते निवारयामः समुपेत्य माधवं किन्नो करिष्यन् कुलवृद्धबान्धवाः मुकुन्दसङ्गान्निमिषार्धदुस्त्यजाद्दैवेन विभ्रंशितदीनचेतसाम् यस्यानुरागललितस्मितवल्गुमन्त्रलीलावलोकपरिरम्भणरासगोष्ठ्याम् नीतास्मनः क्षणमिव क्षणदा विना तं गोप्यः कथन्वतितरेम तमो दुरन्तम् योऽह्नः क्षये व्रजमनन्तसखः परीतो गोपैर्विशन्खुररजश्छुरितालकस्रक् वेणुङ्क्वणन् स्मितकटाक्षनिरीक्षणेन चित्तं क्षिणोति तमृतेऽम्ब कथं भवेम। श्रीशुक उवाच एवं ब्रुवाणा विरहातुराभृशं व्रजस्त्रियः कृष्णनिषक्तमानसाः विसृज्य लज्जां रुरुदुस्म सुस्वरं गोविन्द दामोदर माधवेति स्त्रीणामेवं रुदन्तीनामुदिते सवितर्यथ अक्रूरश्चोदयामास कृतमैत्र्यादिको रथम् गोपास्तमन्वसज्जन्तनन्दाद्याः शकटैस्ततः आदायोपायनं भूरि कुम्भान् गोरससम्भृतान् गोप्यश्च दयितं कृष्णमनुव्रज्यानुरञ्जिताः प्रत्यादेशं भगवतः काङ्क्षन्त्यश्चावतस्थिरे तास्तथा तप्यतीर्वीक्ष्य स्वप्रस्थाने यदुत्तमः सान्त्वयामास सम्प्रेष्यैरायास्य इति दौत्यकैः यावदालक्ष्यते केतुर्यावद्रेणुरथस्य च अनुप्रस्थापितात्मानो लेख्यानीवोपतस्थिरे तानिराशानिववृतुर्गोविन्दविनिवर्तने विशोका अहनीनिन्युर्गायन्त्यः प्रियचेष्टितम् भगवानपि सम्प्राप्तो रामाक्रूरौ तथा नृप रथेन वायुवेगेन कालिन्दीमघनाशिनीम् तत्रोपस्पृश्य पानीयं पीत्वा मृष्टं मणिप्रभम् वृक्षषण्डमुपव्रज्य स रामो रथमाविशत् अक्रूरस्तावुपामन्त्रनिवेश्य च रथोपरि कालिन्द्याह्रदमागम्य स्नानं विधिवदाचरन् निमज्य तस्मिन् सलिले जपन् ब्रह्म सनातनम् तावेव ददृशे क्रूरो रामकृष्णौ समन्वितौ तौ रथस्थौ कथमिह सुतावानकदुन्दुभेः तर्हि स्वित्स्यन्दनेनस्त इत्युन्मज्य व्यचष्टसः तत्रापि च यथा पूर्वमासीनौ पुनरेव सः न्यमज्जद्दर्शनं यन्मे मृषा किं सलिले तयोः भूयस्तत्रापि सोद्राक्षीत् स्तूयमानमहीश्वरम् सिद्धैर्भुजङ्गपतिभिरसुरैर्नतकन्धरैः सहस्रशिरसन्देवं सहस्रफणमौलिनम् नीलाम्बरं विसश्वेतं शृङ्गैः श्वेतमिव स्थितम् तस्योत्सङ्गे घनश्यामं पीतकौशेयवाससम् पुरुषं चतुर्भुजं शान्तं पद्मपत्रारुणेक्षणम् चारुप्रसन्नवदनं चारुहासनिरीक्षणम् शुभ्रून्नसञ्चारुकर्णं सुकपोलारुणाधरम् प्रलम्बपीवरभुजं तुङ्गां सोरस्थलश्रियम् कम्बुकण्ठन्निन्ननाभिं वलिमत्पल्लवोदरम् बृहत्कटितटश्रोणिकरभोरुद्वयान्वितम् चारुजानुयुगं चारुजङ्घायुगलसंयुतम् तुङ्गगुल्फारुणनखव्रातदीद्धितिभिर्वृतम् नवाङ्गुल्यङ्गुष्ठदलैर्विलसत्पादपङ्कजम् महार्हमणिविभ्राजत्किरीटकटकाङ्गदैः कटिसूत्रब्रह्मसूत्रहारनूपुरकुण्डलैः भ्राजमानं पद्मकरं शङ्खचक्रगदाधरम् श्रीवत्सवक्षसं भ्राजत्कौस्तुभं वनमालिनम्
सुनन्दनन्दप्रमुखैः पार्षदैः सनकादिभिः सुरेशैर्ब्रह्मरुद्राद्यैर्नवभिश्च द्विजोत्तमैः प्रह्लादनारदवसुमुखैर्भागवतोत्तमैः स्तूयमानं पृथं मार्गैर्वचोभिरमलात्मभिः श्रिया पुष्ट्या गिरा कान्त्या कीर्त्या तुष्ट्येलया जया विद्यया शक्त्या मायया च निषेवितम् विलोक्य सुभृशं प्रीतो भक्त्या परमया युतः हृष्यत्तनूरुहो भावपरिक्लिन्नात्मलोचनः गिरा गद्गदयास्तौषीत्सत्त्वमालम्ब्य सात्वतः प्रणम्य मूर्ध्ना वहितः कृताञ्जलिपुटः शनैः। श्रीशुक उवाच एवं दृष्ट्वा तमक्रूरः प्रसन्नहृदयेन्द्रियः तुष्टावपुण्डरीकाक्षं भक्त्या वनतकन्धरः। अक्रूर उवाच नतोऽस्म्यहं त्वाखिलहेतुभूतन्नारायणं पूरुषमादिमव्ययम् यन्नाभिजातादरविन्दकोशाद्ब्रह्मा विरासीद्यत एष लोकः भूस्तोऽयमग्निः पवनः खमादिर्महानजादिर्मन इन्द्रियाणि सर्वेन्द्रियार्था विबुधाश्च सर्वे ये हेतवस्ते जगतोऽङ्गभूताः नैते स्वरूपं विदुरात्मनस्ते अजादयोन्यात्मतया गृहीताः अजोऽनुबद्धः स गुणैरजाया गुणात् परं वेद न ते स्वरूपम् त्वां योगिनो यजन्त्यद्धा महापुरुषमीश्वरम् साध्यात्मं साधिभूतं च साधिदैवं च साधवः त्रय्या च विद्यया केचित् त्वां वैवैतानिका द्विजाः यजन्ते विततैर्यज्ञैर्नानारूपामराख्यया एके त्वखिलकर्माणि सन्न्यस्योपशमं गताः ज्ञानिनो ज्ञानयज्ञेन यजन्ति ज्ञानविग्रहम् अन्ये तु संस्कृतात्मानो विधिना विहितेन वै यजन्ति त्वन्मयास्त्वां वै बहुमूर्त्यैकमूर्तिकम् त्वामेवान्ये शिवोक्तेन मार्गेण शिवरूपिणम् बह्वाचार्यविभेदेन भगवन् समुपासते सर्व एव यजन्ति त्वां सर्वदेवमहेश्वरम् येऽप्यन्यदेवता भक्ता यद्यप्यन्यधियः प्रभो यथाद्रिप्रभवा नद्यः पर्जन्यापूरिता विभो विशन्ति सर्वतः सिन्धुं तद्वत्त्वाङ्गतयोऽन्ततः सत्त्वं रजस्तम इति भवतः प्रकृतेर्गुणाः तेषु हि प्राकृताः प्रोता आब्रह्मस्थावरादयः तुभ्यन्नमस्ते स्त्वविषक्तदृष्टये सर्वात्मने सर्वधियाञ्च साक्षिणे गुणप्रवाहोऽयमविद्यया ततः प्रवर्तते देवनृतिर्यगात्मसु अग्निर्मुखन्तेव निरङ्घ्रिरीक्षणं सूर्यो नभो नाभिरथो दिशः श्रुतिः द्यौःकं सुरेन्द्रास्तव बाहवोर्णवाः कुक्षिर्मरुत्प्राणबलं प्रकल्पितम् रोमाणि वृक्षौषधयः शिरोरुहा मेघाः परस्यास्थिनखानि ते द्रयः निमेषणं रात्र्यहनी प्रजापतिर्मेढ्रन्तु वृष्टिस्तव वीर्यमिष्यते त्वय्यव्ययात्मन् पुरुषे प्रकल्पिता लोकाः सपाला बहुजीवसङ्कुलाः यथा जले सञ्जिहते जलौकसोऽप्युदुम्बरे वा मशकामनोमये यानि यानीह रूपाणि क्रीडनार्थं विभर्षिः तैरामृष्टशुचो लोका मुदा गायन्ति ते यशः नमः कारणमत्स्याय प्रलयाब्धिचराय च हयशीर्ष्णे नमस्तुभ्यं मधुकैटभमृत्यवे अकूपाराय बृहते नमो मन्दरधारिणे क्षित्युद्धारविहाराय नमः सूकरमूर्तये नमस्तेऽद्भुतसिंहाय साधुलोकभयापः वामनाय नमस्तुभ्यं क्रान्तत्रिभुवनाय च नमो भृगूणां पतये दृप्तक्षत्रवनच्छिदे नमस्ते रघुवर्याय रावणान्तकराय च नमस्ते वासुदेवाय नमः सङ्कर्षणाय च
प्रद्युम्नाय निरुद्धाय सात्वतां पतये नमः। नमो बुद्धाय शुद्धाय दैत्यदानवमोहिने म्लेच्छप्रायक्षत्रहन्त्रे नमस्ते कल्किरूपिणे। भगवञ्जीवलोकोऽयं मोहितस्तव मायया अहं ममेत्य सद्ग्राहो भ्राम्यते कर्मवर्त्मसु। अहं चात्मात्मजागारदारार्थस्वजनादिषु भ्रमामि स्वप्नकल्पेषु मूढः सुखधिया विभो। अनित्यानात्मदुःखेषु विपर्ययमतिर्ह्यहम् द्वन्द्वारामस्तमोनिष्ठो न जाने त्वां जगत्पते। यथा बुधो जलं हित्वा प्रतिच्छन्नं तदुद्भवैः अभ्येति मृगतृष्णां वै हित्वा हन्त्वा पराङ्मुखः। नोत्सहेऽहं कृपणधीः कामकर्म हतं मनः रोद्धुं प्रमाथिभिश्चाक्षैर्ह्रियमाणमितस्ततः। सोऽहं तवाङ्घ्रुपगतोऽस्म्य सतान्दुरापं यच्चाप्यहं भवदनुग्रहमीश मन्ये। पुंसो भवेद्यर्हि संसरणापवर्गस्त्वय्यब्जनाभसदुपासनया मतिः स्यात्। नमो विज्ञानमात्राय सर्वप्रत्ययहेतवे पुरुषेशप्रधानाय ब्रह्मणेऽनन्तशक्तये। नमस्ते वासुदेवाय सर्वभूतक्षयाय च हृषीकेश नमस्तुभ्यं प्रपन्नं पाहि मां प्रभो। श्रीशुक उवाच स्तुवतस्तस्य भगवान् दर्शयित्वा जले वपुः भूयः समाहरत्कृष्णो नटो नाट्यमिवात्मनः। सोऽपि चान्तर्हितं वीक्ष्य जलादुन्मज्य सत्वरः कृत्वा चावश्यकं सर्वं विस्मितो रथमाविशत्। तमपृच्छदृषीकेशः किं ते दृष्टमिहाद्भुतम् भूमौ वियतितो ये वा तथा त्वां लक्षयामहे। अक्रूर उवाच अद्भुतानीह यावन्ति भूमौ वियति वा जले त्वयि विश्वात्मके तानि किं मे दृष्टं विपश्यतः। यत्राद्भुतानि सर्वाणि भूमौ वियति वा जले तन्त्वानुपश्यतो ब्रह्मन् किं मे दृष्टमिहाद्भुतम्। श्रीशुक उवाच इत्युक्त्वा चोदयामास स्यन्दनङ्गान्दिनीसुतः मधुरामनयद्रामं कृष्णं चैव दिनात्यये। मार्गे ग्रामजनाराजंस्तत्र तत्रोपसङ्गताः वसुदेवसुतौ वीक्ष्य प्रीता दृष्टिन्न चाददुः। तावद्व्रजौकसस्तातनन्दगोपादयोऽग्रतः पुरोपवनमासाद्य प्रतीक्षन्तोऽवतस्थिरे। तान् समेत्याह भगवानक्रूरं जगदीश्वरः गृहीत्वा पाणिना पाणिं प्रश्रितं प्रहसन्निव। भवान् प्रविशतामग्रे सह यानः पुरीं गृहम् वयं त्विहावमुच्याथ तावद्रक्ष्यामहे पुरीम्। अक्रूर उवाच नाहं भवद्भ्यां रहितः प्रवेक्ष्ये मधुरां प्रभो त्यक्तुं नार्हसि मान्नाथ भक्तं ते भक्तवत्सल। आगच्छयामगेहान्नः सनाथान् कुर्वधोक्षज साग्रजः सह गोपालैः सुहृद्भिश्च सुहृत्तमा। पुनीहि पादरजसा गृहान्नो गृहमेधिनाम् यच्छौचेनातितृप्यन्ति पितरः साग्नयः सुराः। अवनिज्याङ्घ्रियुगलमासीच्छलाघ्यो बलिर्मखे ऐश्वर्यमतुलं लेभे गतिं चैकान्तिनान्तु या। आपस्तेऽङ्घ्र्यवने जन्यस्त्रील्लोकान् शुचयो पुनन् शिरसा धत्तयाः शर्वस्वर्याताः सगरात्मजाः। देवदेव जगन्नाथ पुण्यश्रवणकीर्तन यदुत्तमोत्तमश्लोकनारायण नमोऽस्तु ते। श्रीभगवानुवाच आयास्ये भवतो गेहमहमार्यसमन्वितः यदुवर्गद्रुहं हत्वा वितरिष्ये सुहृत्प्रियम्। श्रीशुक उवाच
एवमुक्तो भगवता सोऽक्रूरो विमना इव पुरीं प्रविश्य कंसाय कर्मा वेद्य गृहं ययौ। ततोपराह्णे भगवान् कृष्णः सङ्कर्षणान्वितः मधुरां प्राविशद्गोपैर्दिदृक्षुः परिवारितः। ददर्शतां स्फाटिकतुङ्गगोपुरां बृहत्स्फुरद्धेमकपाटतोरणाम् ताम्रारकोष्ठां परिखादुरासदामुद्यानरम्योपवनालिशोभिताम् सौवर्णशृङ्गाटकहर्म्यनिष्कुटैः श्रेणीसभाभिर्भवनैरुपस्कृताम् वैढूर्यवज्रामलनीलविद्रुमैर्मुक्ता हरिद्भिर्वलभीषु वेदिषु जुष्टेषु ज्वालामुखरन्ध्रकुट्टिमेष्वाविष्टपारावतबर्हिनादिताम् संसिक्तरथ्यापणमार्गचत्वरां प्रकीर्णमाल्याङ्कुरलाजतण्डुलाम् आपूर्णकुम्भैर्दधिचन्दनोक्षितैः प्रसूनदीपावलिभिः सपल्लवैः सवृन्तरम्भाक्रमुकैः सकेतुभिः स्वलङ्कृतद्वारगृहां सपट्टिकैः तां सम्प्रविष्टौ वसुदेवनन्दनौ वृतौ वयस्यैर्नरदेववर्त्मना द्रष्टुं समीयुस्त्वरिताः पुरस्त्रियो हर्म्याणि चैवारुरुहुर्नृपोत्सुकाः काश्चिद्विपर्यकृतवस्त्रभूषणा विस्मृत्य चैकं युगलेष्वथापराः कृतैकवस्त्रश्रवणैकनूपुरा नाक्त्वा द्वितीयं त्वपराश्च लोचनम् अश्नन्त्ययेकास्तदपास्य सोत्सवा अभ्यज्यमाना अकृतोपमज्जनाः स्वपन्त्य उत्थाय निशम्य निःस्वनन्निपाययन्त्योर्भमपोह्यमातरः मनांसि तासामरविन्दलोचनः प्रगल्भलीलाहसितावलोकनैः जहारमत्तद्विरदेन्द्रविक्रमो दृशान् ददच्छ्रीरमणो महोत्सवम् दृष्ट्वा मुहुःश्रुतमनुद्रुतचेतसस्तन्तत्प्रेक्षणोत्स्मितसुधोक्षणलब्धमानाः आनन्दमूर्तिमुपगुह्य दृशात्मलब्धं हृष्यत्वचो जहुरनन्तमरिन्दमाधिम् प्रासादशिखरारूढाः प्रीत्युत्फुल्लमुखाम्बुजाः अभ्यवर्षन्सौ मनस्यैः प्रमदाबलकेशवौ दध्यक्षतैः सोदपात्रैः स्रग्गन्धैरभ्युपायनैः तावानर्चुः प्रमुदितास्तत्र तत्र द्विजातयः रजकङ्कञ्चिदायान्तं रङ्गकारङ्गदाग्रजः दृष्ट्वा याचतवासांसि धौतान्यत्युत्तमानि च देह्यावयोः समुचितान्यङ्गवासांसि चार्हतोः भविष्यति परं श्रेयो दातुस्तेनात्र संशयः स याचितो भगवता परिपूर्णेन सर्वतः साक्षेपं वृषितः प्राह भृत्यो राज्ञः सुदुर्मदः ईदृशान्येव वासांसि नित्यं गिरिवनेचराः परिधत्त किमुद्धृत्ता राजद्रव्याण्यभीप्सथ याताशु बालिशामैवं प्रार्थ्यं यदि जिजीविषा बद्धन्ति घ्नन्ति लुम्पन्ति दृप्तं राजकुलानिः इत्थं विकत्थमानस्य कुपितो देवकीसुतः रजकस्य कराग्रेण शिरः कायादपाहरत् तस्यानुजीविनः सर्वे वासः कोशान् विसृज्य वै दुद्रुवुः सर्वतो मार्गे वासांसि जगृहेच्युतः वसित्वात्मप्रिये वस्त्रे कृष्णः सङ्कर्षणस्तथा शेषाण्या दत्तगोपेभ्यो विसृज्य भुवि कानिचित् ततस्तु वायकः प्रीतस्तयोर्वेषमकल्पयत् विचित्रवर्णैः शैलेयैराकल्पैरनुरूपतः नानालक्षणवेषाभ्यां कृष्णरामौ विरेजतुः स्वलङ्कृतौ बालगजौ पर्वणि वसितेतरौ तस्य प्रसन्नो भगवान् प्रादात् सारूप्यमात्मनः श्रियं च परमां लोके बलैश्वर्यस्मृतीन्द्रियम् ततः सुदाम्नो भवनं मालाकारस्य जग्मतुः तौ दृष्ट्वा स समुत्थाय ननाम शिरसा भुवि तयोरासनमानीय पाद्यं चाथार्हणादिभिः
पूजां सानुगयोश्चक्रे स्रक्ताम्बूलानुलेपनैः प्राहनः सार्थकं जन्म पावितं च कुलं प्रभो पितृदेवर्षयो मह्यं तुष्टाः ह्यागमनेन वाम् भवन्तौ किल विश्वस्य जगतः कारणं परम् अवतीर्णा विहांशेन क्षेमाय च भवाय च न हि वां विषमा दृष्टिः सुहृदोर्जगदात्मनोः समयोः सर्वभूतेषु भजन्तं भजतोरपि शाध्या ज्ञापय मां भृत्यं किमहं करवाणि वाम् पुंसोऽत्यनुग्रहो ह्येष भवद्भिर्यन्नियुज्यते इत्यभिप्रेत्य राजेन्द्रसुदामा प्रीतमानसः शस्तैः सुगन्धैः कुसुमैर्माला विरचिता ददौ ताभिः स्वलङ्कृतौ प्रीतौ कृष्णरामौ सहानुगौ प्रणताय प्रपन्नाय ददतुर्वरदौ वरान् सोऽपि वव्रे चलां भक्तिं तस्मिन्नेवाखिलात्मनि तद्भक्तेषु च सौहार्दं भूतेषु च दयां पराम् इति तस्मै वरं दत्त्वा श्रियं चान्वयवर्धिनीम् बलमायुर्यशः कान्तिं निर्जगामसहाग्रजः श्रीशुक उवाच अथ व्रजन् राजपथेन माधवस्त्रियं गृहीताङ्गविलेपभाजनाम् विलोक्य कुब्जां युवतीं वराननां पप्रच्छ धात्रीं वचसा रसप्रदः का त्वं वरोर्वेतदिहानुलेपनं कस्याङ्गने वा कथयस्व साधुनः देह्यावयोरङ्गविलेपमुत्तमं श्रेयस्ततस्ते न चिराद्भविष्यति सैरन्ध्रुवाच दास्यस्म्यहं ते सुरवर्यसम्मता त्रिवक्रनाम्नी ह्यनुलेपकर्मणि मद्भावितं भोजपतेरतिप्रियं विना युवाङ्कोऽन्यतमस्तदर्हति रूपपेशलमाधुर्यहसितालापवीक्षितैः धर्षितात्मा ददौ सान्द्रमुभयोरनुलेपनम् ततस्तावङ्गरागेण स्ववर्णेतरशोभिना सम्प्राप्तपरभागेन शुशुभातेऽनुरञ्जितौ प्रसन्नो भगवान् कुब्जान् त्रिवक्रां रुचिराननाम् ऋज्वीं कर्तुं मनश्चक्रे दर्शयन् दर्शने फलम् पद्भ्यामाक्रम्य प्रपदे द्व्यङ्गुलोत्तानपाणिना प्रगृह्य चिबुके ह्यास्यमुदनीनमदच्युतः सा तदार्जुसमानाङ्गी बृहच्छ्रोणिपयोधरा मुकुन्दस्पर्शनात् सद्यो बभूव प्रमदोत्तमा ततो रूपगुणौदार्यसम्पन्ना प्राह केशवम् उत्तरीयान्तमाकृष्य सस्मयञ्जातः हृच्छया ये हि वीरगृहं यामो न त्वां त्यक्तुमिहोत्सहे त्वयोन्मथितचित्तायाः प्रसीद पुरुषर्षभ एवं स्त्रिया याच्यमानः कृष्णो रामस्य पश्यतः मुखं वीक्ष्यानुगानाञ्च प्रहसंस्तामुवाचः एष्यामि ते गृहं शुभ्रुपुंसामाधिविकर्शनम् साधितार्थो गृहाणान्नः पान्थानां त्वं परायणम् विसृज्य माध्व्यावाण्या तां व्रजन्मार्गे वणिक्पथैः नानोपायनताम्बूलस्रग्गन्धैः साग्रजोर्चितः ततः पौरान् पृच्छमानो धनुषस्थानमच्युतः तस्मिन् प्रविष्टो ददृशे धनुरैन्द्रमिवाद्भुतम् पुरुषैर्बहुभिर्गुप्तमर्चितं परमर्धिमत् वार्यमाणो नृभिः कृष्णः प्रसह्य धनुराददे करेण वामेन सलीलमुद्धृतं सज्जं च कृत्वा निमिषेण पश्यताम् नृणां विकृष्य प्रबभञ्जमध्यतो यथेक्षुदण्डं मदकर्युरुक्रमः धनुषो भज्यमानस्य शब्दः खं रोदसी दिशः पूरयामास यं श्रुत्वा कंसस्त्रासमुपागमत् तद्रक्षिणः सानुचराः कुपिता आततायिनः ग्रहीतु कामा आवं मृगृह्यतां वध्यतामिति
अथ तान् दुरभिप्रायान् विलोक्य बलकेशवौ क्रुद्धौ धनुष आदाय शकले तांश्च जघ्नतुः। बलं च कंसप्रहितं हत्वा शालामुखात् ततः निष्क्रम्य चेरतुर्हृष्टौ निरीक्ष्य पुरसम्पदः। तयोस्तदद्भुतं वीर्यं निशम्य पुरवासिनः तेजः प्रागल्भ्यरूपं च मेनिरे विबुधोत्तमौ। तयोर्विचरतोऽस्वैरमादित्योस्तमुपेयिवान् कृष्णरामौ वृतौ गोपैः पुराच्छकटमीयतुः। अवनिज्याङ्घ्रियुगलं भुक्त्वा क्षीरोपसेचनम् ऊषतुस्तां सुखं रात्रिं ज्ञात्वा कंसचिकीर्षितम्। कंसस्तु धनुषो भङ्गं रक्षिणां स्वबलस्य च वधन्निशम्य गोविन्दरामविक्रीडितं परम्। दीर्घप्रजागरो भीतो दुर्निमित्तानि दुर्मतिः बहून्यचष्टो भयथा मृत्योर्दौत्यकराणि च। अदर्शनं स्वशिरसः प्रतिरूपेषु सत्स्वपि असत्यपि द्वितीये च द्वैरूप्यं ज्योतिषां तथा। छिद्रप्रतीतिश्छायायां प्राणघोषानुपश्रुतिः स्वर्णप्रतीतिर्वृक्षेषु स्वपदानामदर्शनम्। स्वप्ने प्रेतपरिष्वङ्गः खरयानं विसादनम् यायान्नलदमाल्येकस्तैलाभ्यङ्गो दिगम्बरः। अन्यानि चेत्थं भूतानि स्वप्नजागरितानि च पश्यन्मरणसन्त्रस्तो निद्रां लेभेन चिन्तया। व्युष्टायान्निशिकौरव्यसूर्ये चाभिसमुत्थिते कारयामास वै कंसो मल्लक्रीडामहोत्सवम्। आनर्चुः पुरुषारङ्गं तूर्यभिर्यश्च जघ्निरे मञ्चाश्चालङ्कृतास्रग्भिः पताकाचैलतोरणैः। तेषु पौरा जानपदा ब्रह्मक्षत्रपुरोगमाः यथोपजोषं विविशू राजानश्च कृतासनाः। कंसः परिवृतो मात्यैराजमञ्च उपाविशत् मण्डलेश्वरमध्यस्थो हृदयेन विदूयता। वाद्यमानेषु तूर्येषु मल्लतालोत्तरेषु च मल्लास्वलङ्कृता दृप्ताः सोपाध्यायाः समाविशन्। चाणूरो मुष्टिकः कूटश्छलः कोसल एव च त आसेदुरुपस्थानं वल्गुवाद्यप्रहर्षिताः। नन्दगोपादयो गोपा भोजराजसमाहुताः निवेदितोपायनास्त एकस्मिन् मञ्च आविशन्। श्रीशुक उवाच अथ कृष्णश्च रामश्च कृतशौचौ परन्तपौ मल्लदुन्दुभिनिर्घोषं श्रुत्वा द्रष्टुमुपेयतुः। रङ्गद्वारं समासाद्य तस्मिन् गजमवस्थितम् अपश्यत् कुवलयापीडं कृष्णोऽम्बष्ठप्रचोदितम्। बद्ध्वा परिकरं शौरिः समूह्य कुटिलालकान् उवाच हस्तिपं वाचा मेघनादगभीरया। अम्बष्ठाम्बष्ठमार्गन्नौदेह्यपक्राममाचिरम् नो चेत् सकुञ्जरं त्वाद्य नयामि यमसादनम्। एवं निर्भर्त्सितोऽम्बष्ठः कुपितः कोपितं गजम् चोदयामास कृष्णाय कालान्तकयमोपमम्। करीन्द्रस्तमभिद्रुत्य करेण तरसा ग्रहीत् कराद्विगलितः सोमुन्निहत्याङ्घ्रिष्वलीयत। सङ्क्रुद्धस्तमचक्षाणो घ्राणदृष्टिः स केशवम् परामृशत्पुष्करेण स प्रसह्य विनिर्गतः। पुच्छे प्रगृह्यातिबलं धनुषः 25 विचकर्ष यथा नागं सुपर्ण इव लीलया। सपर्यावर्तमानेन सव्यदक्षिणतोच्युतः बभ्रामभ्राम्यमाणेन गोवत्सेनेव बालकः। ततोऽभिमुखमभ्येत्य पाणिना हत्यवारणम् प्राद्रवन् यापयामास स्पृश्यमानः पदे पदे।
स धावन् क्रीडया भूमौ पतित्वा सहसोत्थितः तं मत्वा पतितं क्रुद्धो दन्ताभ्यां सोहनत्क्षितिम् स्वविक्रमे प्रतिहते कुञ्जरेन्द्रोत्यमर्षितः चोद्यमानो महामात्रैः कृष्णमभ्यद्रवदृशा तमापतन्तमासाद्य भगवान् मधुसूदनः प्रगृह्य पाणिना हस्तं पातयामास भूतले पतितस्य पदाक्रम्य मृगेन्द्र इव लीलया दन्तमुत्पाट्य तेनेमं हस्तिपाश्चाहनद्धरिः मृतकन्द्विपमुत्सृज्य दन्तपाणी विरेजतुः अंसन्यस्तविषाणासृङ्मदबिन्दुभिरङ्कितौ विरूढस्वेदकणिकवदनाम्बुरुहावुभौ वृतौ गोपैः कतिपयैर्बलदेवजनार्दनौ रङ्गं विविशतो राजन् गजदन्तवरायुधौ मल्लानामशनिर्नृणान् नरवरस्त्रीणां स्मरो मूर्तिमान् गोपानां स्वजनो सतां क्षितिभृतां शास्ता स्वपित्रोः शिशुः मृत्युर्भोजपतेर्विधातृविहितस्तत्त्वं परं गिनां वृष्णीनां च पतिः सदैव शुशुभे रङ्गेऽच्युतः साग्रजः हतं कुवलया पीडन् दृष्ट्वा तावपि दुर्जयौ कंसो मनस्व्यपि तदा भृशमुद्विविजे नृप तौ रेजतौ रङ्गगतौ महाभुजौ विचित्रवेषाभरणस्रगम्बरौ यथा नटा उत्तमवेषधारिणौ मनःक्षिपन्तौ प्रभया निरीक्षताम् निरीक्ष्यता उत्तमपुरुषौ जनामञ्चस्थिता नागरराष्ट्रका नृप प्रहर्षवेगोत्कलिते क्षणाननाः पपुर्नतृप्ता नयनैस्तदाननम् पिबन्त इव चक्षुर्भ्यां लिहन्त इव जिह्वया जिघ्रन्त इव नासाभ्यां श्लिष्यन्त इव बाहुभिः ऊचुः परस्परन्ते वै यथा दृष्टं यथा श्रुतम् तद्रूपगुणमाधुर्यप्रागल्भ्यस्मारिता इव एतौ भगवतः साक्षाद् हरेर्नारायणस्य हि अवतीर्णा विहांशेन वसुदेवस्य वेश्मनि स एष किल देवक्याञ्जातो नीतश्च गोकुलम् कालमेतं वसङ्गूढो ववृधे नन्दवेश्मनि पूतनानेन नीतान्तं चक्रवातश्च दानवः अर्जुनौ धेनुकः केशी गुह्यकोऽन्ये च तद्विधाः गावः सपाला एतेन दावाग्नेः परिमोचिताः कालियोदमितः सर्पः शक्रश्च विमदः कृतः सप्ताहमेकहस्तेन धृतोऽद्रिप्रवरो मुना वर्षवाताशनिभ्यश्च परित्रातं च गोकुलम् गोप्योऽस्य नित्यमुदितहसितप्रेक्षणं मुखम् पश्यन्त्यो विविधांस्तापांस्तरन्ति स्माश्रमं मुदा वदन्त्यनेन वंशोऽयं यदोः सुबहुविश्रुतः श्रियं यशो महत्त्वं च लप्स्यते परिरक्षितः अयं चास्याग्रजः श्रीमान् रामः कमललोचनः प्रलम्बो निहतो येन बहवो धेनुकादयः जनेष्वेवं ब्रुवाणेषु तूर्येषु निनदत्सु च कृष्णरामौ समाभाष्य चाणूरो वाक्यमब्रवीत् हे नन्दसूनो हे राम भवन्तौ वीर्यसम्मतौ नियुद्धकुशलौ श्रुत्वा राज्ञाहूतौ दिदृक्षुणा प्रियं राज्ञः प्रकुर्वन्त्यः श्रेयो विन्दन्ति वै प्रजाः मनसा कर्मणा वाचा विपरीतमतोऽन्यथा नित्यं प्रमुदिता गोपा वत्सपालास्तथा स्फुटम् वनेषु मल्लयुद्धेन क्रीडन्तश्चारयन्ति गाः तस्माद्राज्ञः प्रियं यूयं वयं च करवामहे भूतानि नः प्रसीदन्ति सर्वभूतमयो नृपः तन्निशम्याब्रवीत् कृष्णो देशकालोचितं वचः नियुद्धमात्मनोऽभीष्टं मन्यमानोऽभिनन्द्य च श्रीभगवानुवाच प्रजाभोजपतेर्यूयं वयं चापि वनेचराः
करवामप्रियन्नित्यन्तन्नः परमनुग्रहः बाला वयं तुल्यबलैः क्रीडिष्यामो यथोचितम् भवेन्नियुद्धं मा धर्मस्पृशेन्मल्लसभासदः चाणूर उवाच न बालो न किशोरस्त्वं बलश्च बलिनां वरः लीलये भो हतो येन सहस्रद्विपसत्वभृत् तस्माद्भवद्भ्यां बलिभिर्योद्धव्यन्नानयोऽत्र वै मयि विक्रमवार्ष्णेयबलेन सह मुष्टिकः श्रीशुक उवाच एवं चिन्तितसङ्कल्पो भगवान् मधुसूदनः आससादः चाणूरं मुष्टिकं रोहिणीसुतः आस्फोट्य हस्तौ हस्ताभ्यामूरु चैव परस्परम् विसृज्य भूयः सङ्गम्य परिक्रम्य परस्परम् हस्ताभ्यां हस्तयोर्बद्ध्वा पद्भ्यामेव च पादयोः विचकर्षतुरन्योन्यं प्रसह्य विजिगीषया अरत्नी द्वे अरत्निभ्यां जानुभ्यां चैव जानुनी शिरः शीर्ष्णोरसोरस्तावन्योन्यमभिजघ्नतुः परिभ्रामणविक्षेपपरिरम्भावपातनैः उत्सर्पणापसर्पैश्चाप्यन्योन्यं प्रत्ययुध्यतम् उत्थापनैरुन्नयनैश्चालनैस्थापनैरपि परस्परं जिगीषन्तावन्योन्यमभिचक्रतुः तद्बालबलवद्युद्धं समेताः सर्वयोषितः ऊचुः परस्परं प्रेक्ष्य सानुकम्पावरूथशः महानयं बता धर्म येषां राजसभासदाम् ये बालबलवद्युद्धं राज्ञोऽन्विच्छन्ति पश्यतः क्व वज्रसारसर्वाङ्गौ मल्लौ शैलेन्द्रसन्निभौ क्व चातिसुकुमाराङ्गौ किशोरौ नाप्तयौवनौ धर्मव्यतिक्रमो ह्यस्य समाजस्य ध्रुवं भवेत् यत्राधर्मः समुत्तिष्ठेन्न स्थेयं तत्र कर्हिचित् न सभां प्रविशेत् प्राज्ञः सभ्यदोषाननुस्मरन् अब्रुवन् विब्रुवन्नज्ञो नरः किल्बिषमश्नुते वल्गतः शत्रुमभितः कृष्णस्य वदनाम्बुजम् वीक्ष्यतां श्रमवार्युक्तं पद्मकोशमिवाम्बुभिः किन्न पश्यत रामस्य मुखमाताम्रलोचनम् मुष्टिकं प्रतिसामर्षहाससंरम्भशोभनम् पुण्याबतव्रजभुवो यदयन् नृलिङ्गगूढः पुराणपुरुषो वनचित्रमाल्यः गाश्चारयन् सह बलः क्वणयश्च वेणुं विक्रीडयाञ्चति गिरावमरार्चिताङ्घ्रिः गोप्यस्तपः किमचरन् यदमुष्यरूपं लावण्यसारमथनोत्थमनन्यसिद्धम् दृग्भिः पिबन्त्यनुसवाभिनवन् दुरापमेकान्तधाम यशसः श्रिय ईश्वरस्य या दोहने वहनने मथनोपजल्पप्रेङ्खेङ्खनार्भरुदितो क्षणमज्जनादौ गायन्ति चैनमनुरक्तधियो श्रुकण्ठ्यः पुण्या व्रजस्त्रिय उरुक्रमचित्तयामाः प्रातर्व्रजाद्व्रजत आविशतश्च सायं गोभिः समं क्वणयतोऽस्य निशम्य वेणुम् निर्गत्य तूर्णमबलाः पथि भूरि पुण्याः पश्यन्ति सस्मितमुखं सदयावलोकम् एवं प्रभाषमाणासु स्त्रीषु योगेश्वरो हरिः शत्रुं हन्तुं मनश्चक्रे भगवान् भरतर्षभ तैस्तैर्नियुद्धविधिभिर्विविधैरच्युतेतरौ युधाते तथान्योन्यं तथैव बलमुष्टिकौ भगवद्गात्रनिष्पातैर्वज्रनिष्पेषनिष्ठुरैः चाणूरो भज्यमानाङ्गो मुहुर्ग्लानिमवापः सस्येन वेग उत्पत्त्यमुष्टीकृत्य करावुभौ भगवन्तं वासुदेवं क्रुद्धो वक्षस्य ताडयत् नाचलत्तत्प्रहारेण स्रजाहत इव द्विपः बाह्वोर्निगृह्य चाणूरं बहुशो भ्रामयन् हरिः भूपृष्ठे पोथयामास तरसा क्षीणजीवितम्
विस्रस्ता कल्पकेशस्रगिन्द्रध्वज इवापतत्। तथैव मुष्टिकः पूर्वं स्वमुष्ट्याभिहतेन वै बलभद्रेण बलिना तलेनाभिहतो भृशम्। प्रवेपितः स रुधिरमुद्वमन्मुखतोर्दितः व्यसुः पपातोर्व्युपस्थे वाताहत इवाङ्घ्रिपः। ततः कूटमनुप्राप्तं रामः प्रहरतां वरः अवधील्लीलया राजन् सावज्ञं वाममुष्टिना। तथैव हि छलः कृष्णपदापहतशीर्षकः द्विधा विदीर्णः कोसलक उभावपि निपेततुः। चाणूरे मुष्टिके कूटे छले कोसलके हते शेषाः प्रदुद्रुवुर्मल्लाः सर्वे प्राणपरीप्सवः। गोपान्वयस्यानाकृष्य तैः संसृज्य विजह्रतुः वाद्यमानेषु तूर्येषु वल्गन्तौ रुतनूपुरौ। जनाः प्रजहृषुः सर्वे कर्मणा रामकृष्णयोः ऋतेकं संविप्रमुख्याः साधवः साधुसाध्विति। हतेषु मल्लवर्येषु विद्रुतेषु च भोजराट् न्यवारयत्स्वतूर्याणि वाक्यं चेदमुवाचः। निस्सारयत दुर्वृत्तौ वसुदेवात्मजौ पुरात् धनं हरत गोपानान्नन्दं बध्नीत दुर्मतिम्। वसुदेवस्तु दुर्मेधा हन्यतामाश्वसत्तमः उग्रसेनः पिता चापि सानुगः परपक्षगः। एवं विकत्थमाने वैकंसे प्रकुपितो व्ययः लघिम्नोत्पत्य तरसा मञ्चमुत्तुङ्गमारुहत्। तमाविशन्तमालोक्य मृत्युमात्मन आसनात् मनस्वी सहसोत्थाय जगृहे सोऽसि चर्मणि। तं खड्गपाणिं विचरन्तमाशुष्येनं यथा दक्षिणसव्यमम्बरे समग्रहीद्दुर्विषहोग्रतेजा यथोरगन्तार्क्ष्यसुतः प्रसह्य। प्रगृह्य केशेषु चलत्किरीटं निपात्य रङ्गोपरि तुङ्गमञ्चात् तस्योपरिष्टात् स्वयमब्जनाभः पपात विश्वाश्रय आत्मतन्त्रः। कंसोऽपि कृष्णेन जगत्त्रयैकनिवासभूतेन निपात्य सोऽधः। तेनात्मतन्त्रेण च पीडितोऽसुन्तत्याज राजन्निमिषान्तरेण। कंसं परेतं विचकर्ष भूमौ हरिर्यथेभं जगतो विपश्यतः। हाहेति शब्दः सुमहांस्तदा भूदुदीरितः सर्वजनैर्नरेन्द्र। स नित्यदोद्विग्नधिया तमीश्वरं पिबन्नदन्वा विचरन् स्वपन् श्वसन्। ददर्श चक्रायुधमग्रतो यतस्तदेव रूपं दुरवापमाप। तस्यानुजाभ्रातरोष्टौ कङ्कन्यग्रोधकादयः अभ्यधावन्नतिक्रुद्धा भ्रातुर्निर्वेशकारिणः। तथातिरभसांस्तांस्तु संयतान् रोहिणीसुतः अहन्परिघमुद्यम्य पशूनिव मृगाधिपः। नेदुर्दुन्दुभयो व्योम्निब्रह्मेशाद्या विभूतयः पुष्पैः किरन्तस्तं प्रीताः शशंसुर्ननृतुस्त्रियः। तेषां स्त्रियो महाराजसुहृन्मरणदुःखिताः तत्राभीयुर्विनिघ्नन्त्यस्वशीर्षाण्यश्रुलोचनाः। शयानान् वीरशय्यायां पतीनालिङ्ग्य शोचतीः विलेपुः सुस्वरन्नार्यो विसृजन्त्यो मुहुः शुचः। हा नाथ प्रियधर्मज्ञकरुणानाथ वत्सल त्वया हतेन निहता वयन्ते सगृहप्रजाः। त्वया विरहिता पत्या पुरीयं भरतर्षभ न शोभते वयमिव निवृत्तोत्सवमङ्गला। अनागसान् त्वं भूतानां कृतवान् द्रोहमुल्बणम् तेने मां भोदशान्नीतो भूतधृक्को लभेतशम्। सर्वेषामिह भूतानामेष हि प्रभवाप्ययः गोप्ता च तदवध्यायी न क्वचित् सुखमेधते। श्रीशुक उवाच राजयोषित आश्वास्य भगवान् लोकभावनः यामाहुर्लौकिकीं संस्थां हतानां समकारयत्।
मातरं पितरं चैव मोचयित्वाथ बन्धनात् रामकृष्णौ ववन्दाते शिरसा स्पृश्य पादयोः देवकी वसुदेवश्च विज्ञाय जगदीश्वरौ कृतसंवन्दनौ पुत्रौ सस्वजातेन शङ्कितौ